स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः शान्तिः शान्तिः। भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षभिर्यजत्राः स्त्रैरङ्गैस्तुष्टुवागुंसस्तनूभिः व्यसेम देवहितैयदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्ताक्षो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु आपमापामपः सर्वाः अस्मादितो मुतः अग्निर्वायुश्च सूर्यश्च दहदन्तस्करद्धियः वायुवश्वारश्मिवदयः मरीत्यात्मानो ध्रुवः देवी भुवनसूवरेः पुत्रवत्वाय मेरुद महानाम्नेर्महामानाः महतो महसस्वः देवी स्पर्जन्यसूवरीः पुत्रवत्वाय मेरुद अपाश्यश्निमपारक्षः अपाश्यश्निमपारघम् अपाग्रामपचावर्त्यम् अपदेवीरितोहित वज्रं देवीरजिताक्षित भुवनं देवसूवरीः आदित्यानदितिं देवीं योनिनोर्ध्वमुदीशत शिवानुष्यन्तमा भवन्तु दिव्या आपोषदयः स्मरणेकादरस्वदे मा देव्योमदन्दशे अमुतः श्रुतौ जतयो द्वे च स्मृति प्रत्यक्षमैतिह्यम् अनुमानुत्यनुष्ठयम् एतैरादित्यमण्डलं सर्वैरेव विधास्यते सूर्यमरीचिमाधत्ते सर्वस्माद्भुवनाधरि तस्याः पाकविजयतेन स्मृतिं कालविजयजनम् तदीव प्रभवात् काचित् अक्षय्यात्यन्दते यथा तान्मध्यो विदमायन्ति सोरस्सती न निवर्तते एवं नानादमुत्थानाः कालाः संवत्सरगृहीताः अनुदश्च महदश्च सर्वे तव मयन्त्रितं शतैः सर्वैः समाविष्टः ओर्सन्न निवर्तते अधिसंवत्सरम्।